सर्वेभ्यो नमः। अस्मिन् सभागारे समुपस्थिताः विद्वत्प्रवराः निर्णायक महोदयाः भ्रातरो भगिन्यश्च भवतीनां च समक्षे अद्य अहं विश्वशान्तिराधारः संस्कृतम् इति विषयम् अधिकृत्य विवक्ष्यामि। अद्यत्वे अस्माकं राष्ट्रे नैकविधाः समस्याः वर्तन्ते, यथा भ्रष्टाचारः, आतंकवादः, व्यभिचारः, प्रदूषणं, मांसाहारः, जातिवादः, समाजवादः, अंधविश्वास इत्यादयश्च। एतासां समस्यानां समाधानं येन भवितुमर्हति तत् वर्तते गुरुकुलम्। गुरुकुलीय शिक्षा च गुरुकुल शिक्षा प्रणाली सभ्यता, शिष्टता, संस्कृत्यादीनां च ज्ञानं प्रददाति। यावत्यां मात्रायां मध्ये संस्कृत भाषा दृश्यते तस्याः कारणं गुरुकुलम्। यतो हि गुरुकुलातिरिक्तं न क्वचित् संस्कृत वाग्व्यवहारः। गुरुकुले अधीयमानानां छात्राणां सम्पूर्ण वाग्व्यवहारः संस्कृत भाषायामेव भवति। संस्कृत भाषा भारतवर्षस्य बहुमूल्यनिधिः वर्तते। भारतवर्षे यावत्योऽपि भाषाः प्रचलिताः सन्ति तासां सर्वासां मूलोत्पादिका भाषा संस्कृत भाषा एव अस्ति। अन्यच्च विश्वस्य आदिभूताः ज्ञानविज्ञानराशयः स्वतः प्रमाणभूताः चत्वारो वेदाः, उपवेदाः, स्मृतयः, उपनिषदः, ब्राह्मणग्रन्थाः, षडङ्गानि च संस्कृत भाषायामेव विद्यन्ते। संस्कृतस्य महत्त्वं तु अनेनैव प्रतिभाति यत् सर्वासां भाषाणां साहित्यं संस्कृतेन सततं समृद्धं वर्तते। निखिलमपि वैदिकवाङ्मयं, रामायणं, धर्मग्रन्थाश्च संस्कृतभाषायाः गौरवम् अभिवर्धन्ते। अद्यापि भारतीयसंस्कृतेः प्रसारः संस्कृतेन विना सर्वदा असम्भवः एव। मुख्यतया वेदज्ञानार्थं संस्कृतम् आवश्यकम्। उक्तमपि रक्षार्थं वेदानां मध्ये व्याकरणम् अर्थात् व्याकरणज मनुष्य एव वेदानां रक्षणे समर्थो भवति। संस्कृतेन विना वेदाः परिपालयितुं न शक्याः। वसुधैव कुटुम्बकं मा भ्राता भ्रातरं वीक्षन्मा स्वसारमुत स्वसा मातृदेवो भव पितृदेवो भव इत्यादीनि आदर्शवाक्यानि संस्कृत भाषायामेव राजन्ते। एतेषां पालनेन विश्वशान्तिः सुनिश्चिता एव। विश्वे समाजे राष्ट्रे च शान्तिः कथं स्यादिति प्रतिपादयन्तः अनेके मन्त्राः, सूक्तयः, श्लोकाश्च संस्कृत भाषायामेव विद्यन्ते। यथा यशः कीर्तिश्च ईष्यमाणः मनुष्यः किं कुर्यात् इति निर्देशयन् महर्षि मनुः लिखति अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशो बलम्। अर्थात् अभिवादनशीलस्य तथा वृद्धजनानाम् उपसेविनः मनुष्यस्य आयुः, विद्या, यशः, बलं च एते सदैव वर्धन्ते। तथा च अद्भिर्गात्राणि शुध्यन्ते मनः सत्येन शुध्यति विद्या तपोभ्यां भूतात्मा बुद्धि ज्ञानेन शुध्यति। अर्थात् जलेन तु वैश्यस्य अवयवाः, सत्यचरणेन मनः, विद्यातपोभ्यां जीवात्मा, अन्यत् ज्ञानेन च बुद्धिः शुध्यति। कथनस्य भावः काश्यां हरिद्वारस्थलेषु गत्वा गङ्गास्नानेन जलाभिषेकेन आन्तरिकशुद्धिः न जायते, अपि तु जलेन तु बाह्यशरीरस्य शुद्धिः भवति। जलाभिषेकः, गङ्गास्नानम् इत्यादीनि कर्माणि आस्थामात्रमेव भवितुं शक्नुवन्ति, पापनाशकं कदापि नहि। तात्पर्यमिदं संस्कृताध्ययनेन एव इत्थं प्रकारकाणां कुरीतीनां निराकरणं भविष्यति, राष्ट्रे शान्तिः भवितुं शक्नोति। आधुनिकयुगे सन्तोषाभिधयो न कश्चित् उपायः वर्तते। सर्वे स्वार्थमिच्छन्ति, न परिज्ञानं चिन्तयन्ति। विश्वशान्तिः उत्तमशासनाय स्यात् इति समाधानरूपेण सामवेदस्य मन्त्रे उक्तम्। ओम न तमंगो न दुरितं देवासो अष्टमर्त्यं सजोषसो यमर्यमा मित्रो नयति वरुणो अतिद्विषः। मंत्रे अस्मिन् उत्तमशासनाय त्रयाणां तथ्यानाम् आवश्यक निर्देशो वर्तते। प्रथमः शास्त्रे न्यायः उत्तमोत्तमः समय च स्यात्। द्वितीयः नृपः शासकवर्गे वा प्रजापति निजसन्ततिवत् वर्तेत्। तृतीयः शत्रुभ्यः राष्ट्ररक्षितः स्यात्। अद्यत्वे मनुष्याय महती आवश्यकता वर्तते सौमनस्य मैत्रीभावनायाश्च इति भावेन यजुर्वेदस्य मन्त्रे उक्तम् मित्रस्य अहं चक्षुषा सर्वाणि भूतानि समीक्षन्तां मित्रस्य चक्षुषा समीक्षामहे। वयं समस्त प्राणिमात्रं मित्रदृष्ट्या पश्येम। अपरेकविकटा समस्या वर्तते प्रदूषणं। जनाः अनेकविधैः कर्मभिः वातावरणं प्रदूषयन्ति। वातावरणशुद्धये वेदेषु यज्ञो अननुपायः यथोक्तम् अथर्ववेदे सायं सायं गृहपतिनो अग्निः प्रातः प्रातः समनस्य दाता वसुर्वसुर्वसुदान एति वयं पेन्धानस्तन्वं पुषेम। अर्थात् सायमुतेन अग्निहोत्रेण प्रातः कालपर्यन्तं वायुमण्डलो प्रभावितो भवति। प्रातः
विदितं यदि जनाः वेदाचानुसारं यज्ञं कुरुश्चेत् न कदाचित् पर्यावरण दूषितो भविष्यति। संस्कृताध्ययनस्य उपादेयतायां यजुर्वेदे प्रतिपादितं स प्रथमः संस्कृतविषयवारः स प्रथमो मित्रो वरुणो अग्निः। संस्कृतभाषायां परिज्ञाता संस्कृति अक्षुण्णा वर्तते। इत्थं विविधैः प्रमाणैः सुस्पष्टं यत् विश्वे शान्तिराधारः संस्कृतभाषा तथा संस्कृतभाषायां लिखिताः ग्रन्थाः एव विद्यन्ते। संस्कृतं संस्कृतिस्तथा इति निश्चयप्रतं। संस्कृते संस्कृते जेया संस्कृते सकला कला संस्कृते सकलं ज्ञानं संस्कृते किन्न विद्यते। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा।